श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। देवो नः शुभमातनोतु दशधा निर्वर्तयन् भूमिकाम् रङ्गे धाम निलब्धनिर्भररसैरध्यक्षितो भावुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयं बिभ्रति। यद्धर्मैरिगधर्मिणी विहरते नानाकृतिर्नायिका देवो नः शुभमातनोतु दशधा निर्वर्तयन् भूमिकाम् रङ्गे धाम निलब्धनिर्भररसैरध्यक्षितो भावुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयं बिभ्रति। यद्धर्मैरिगधर्मिणी विहरते नानाकृतिर्नायिका निर्मग्नश्रुतिजालमार्गनदशा दत्तक्षणैर्वीक्षणैः अन्तस्तन्वदिवारविन्दगहनान्यहुदन्वतीनामपाम् निष्पत्यूहतरङ्गरिङ्गनमितः प्रत्यूढपाथच्छडा डोळारोगसदोहळम् भगवतो मास्त्यं वपुः पातु नः। अव्यासुर्भुवनत्रयी मणिभृतं कण्डूजनैरद्रिणा निद्राणस्य परस्य कूर्मवपुषो निःश्वासवातोर्मयः यद्विक्षेपणसंस्कृतो दधिपय प्रेङ्कोळपर्यङ्किका नित्यारोहणनिर्वृतो विहरते देवः सहैव श्रिया गोपाजेतनिशं जगन्ति गुहना पोत्री पवित्रीकृतब्रह्माण्ड प्रलयोर्मिघोषगुरुभिर्घोणारवैर्गुर्गुरैः यद्दंष्ट्राङ्कुरकोटिघाटघटना निष्कम्बनित्यस्थितिः ब्रह्मस्तम्भमसौ दशो भगवती मुस्तेव विश्वम्भरा प्रत्यादिष्टपुरातनप्रहरणग्रामः क्षणं पाणिजैः अव्यात्रीनि जगन्त्यकुण्ठमहिमा वैकुण्ठकण्ठीरवः यत्प्रादुर्भवनादवन्ध्यजठरा यादृच्छिकाद्वेधसाम् या काचित् सहसा महासुरगृहस्थूना पितामह्यभूत् व्रीडाविद्धवदान्यदानवयशो नासीरधाटी भटः त्रय्यक्षं मकुटं पुनन्नवतुनस्त्रैविक्रमो विक्रमः यत्प्रस्तावसमुच्छितध्वजपटी वृत्तान्तसिद्धान्तिभिः स्रोतोभिः सुरसिन्धुरष्टसुदिशा सौधेषु दोधूयते क्रोधाग्निं जमदग्निपीडनभवं सन्दर्पयिष्यन् क्रमात् अक्षत्रामिह सन्ततक्षयजिमां त्रिसप्त कृत्वः क्षितिम् दत्त्वा कर्मणि दक्षिणां क्वचनताम् आस्कन्द्य सिन्धुं वसन् अब्रह्मण्यमपाकरोतु भगवान् आब्रह्मकीटं मुनिः पारावारपयो विशोषणकला पारीनकालानलज्वालाजालविहारहारविशिख व्यापारघोरक्रमः सर्वावस्थसकृत्प्रपन्नजनता संरक्षणैकौ रती धर्मो विग्रहवाणधर्मविरतिं धन्वी सतन्वीतनः फक्कट्कौरवपट्टनप्रभृतय प्रास्तप्रलम्बादयः तालाङ्कस्य तथा विधा विहृतय स्तन्वन्तु भद्रानिनः क्षीरं शर्करये वयाभिरपृथक् भूताः प्रभूतैर्गुणैः आकौमारकमस्वदन्त जगते कृष्णस्य ताः केलयः नाथायैव नमः पदं भवतु न श्चित्रैश्चरित्रक्रमैः भूयोभिर्भुवनान्यमूनिगुहना गोपाय गोपायते कालिन्दीरसिकाय काळियफणिस्पारस्फटावाटिका रङ्गोत्सङ्गविशङ्खचङ्क्रमधुरा पर्याय चर्यायते
भाविन्या दशजा भवन्निगभवद्ध्वंसा जनः कल्पताम् कल्की विष्णुयशस्सुतः कलिकथा कालुष्यकूलङ्कषः निःशेषक्षतकण्ठके क्षितितले धाराजलौघैर्ध्रुवम् धर्मम् कार्तयुगम् प्ररोहयति यन् निस्त्रिंश धाराधरः इच्छामीन विहारकच्छपमहापोत्रिन् यदृच्छाहरे रक्षावामनरोषरामकरुणा काकुत्स्थहेलाहलिन् क्रीडावल्लवकल्कवाहनदशा कल्किन्निधिप्रत्यहम् जल्पन्तः पुरुषाः पुनन्ति भुवनम् पुण्यौघपन्यापणाः इच्छामीन विहारकच्छपमहापोत्रिन् यदृच्छाहरे रक्षावामनरोषरामकरुणा काकुत्स्थहेलाहलिन् क्रीडावल्लवकल्कवाहनदशा कल्किन्निति प्रत्यहम् जल्पन्तः पुरुषाः पुनन्ति भुवनम् पुण्यौघपन्यापनाः विद्योदन्वति वेङ्कटेश्वरकवो जातम् जगन्मङ्गलम् देवेशस्य दशावतारविषयम् स्तोत्रम् विवक्षेतयः वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परामानसे शुद्धिः कापि तनौ दिशासु दशसु ख्यातिः शुभा जृम्भते विद्योदन्वति वेङ्कटेश्वरकवौ जातम् जगन्मङ्गलम् देवेशस्य दशावतारविषयम् स्तोत्रम् विवक्षेतयः वक्त्रे तस्य सरस्वती बहुमुखी भक्तिः परामानसे शुद्धिः कापि तनौ दिशासु दशसु ख्यातिः शुभा जृम्भते कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्त गुरवे नमः।